आदिपुरुषः स जातोऽत्यलिष्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाच्यम् ग्रीष्म युग्मः शरद्धवे सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवाय यज्ञम् कर्माणाः अबध्नन् पुरुषम् वशम् तम् यज्ञम् बर्हिष प्रोक्षन् पुरुषम् जातमग्रतः तेन देवाय जन्त साध्या ऋषयश्च ये तस्मात् सर्वोदः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ अथ पुरुषो हवै नारायणो कामयत प्रजास्वजेयते नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च वायुज्योतिराप पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वशवः सर्वाणि चक्षन्दायुंसि नारायणादेव समुत्पद्यन्ते या वा पृथिव्यो च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वम् यद्भूतं यक्षभव्यम् निष्कलं वा निरञ्जनो निर्विकल्पो निराख्यात शुद्धो देव एको नारायणः अद्वितीयोऽस्ति कश्चित् च एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति. When we are writing mantras, that time we have to simply listen this mantra. That is our instruction too. Why you are saying that much loud? This vibration comes to your body and cure all your healthy problems. So that's why we have to please listen that mantras. Simply close your eyes or whatever. Simply listen. Don't. Om Om Ityagre Praharet Namayeti Paschat Narayanaye Uparishtat Om Ityegaksharam Namayeti Akshare